नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमद मेल्पत्तूर नारायण भट्टपादेन विरचितात् श्रीमन्नारायणीयात् पृथुचरितमिति 18तम दशकात् समुद्धृतः सप्तमः श्लोकः अहमत्र पठामि। आत्मानं यजति मघैस्तुयि त्रिधामन् आरब्धे शततमवाजिमेधयागे स्पर्धालु शतमघ येत्य नीजवेषो हृत्वाश्वं तव तनयात् पराजितोऽभूत्। अथ श्लोकस्य पदच्छेदः। आत्मानं यजति मघैः त्वयि त्रिधामन् आरब्धे शततमवाजिमेधयागे स्पर्धालुः शतमघः येत्य नीजवेषः हृत्वा अश्वं तव तनयाद् पराजितः अभूत्। अनन्तरं श्लोकस्य अन्वयः। हे त्रिधामन्, मघैः त्वयि आत्मानं यजति सति शततमवाजिमेधयागे आरब्धे स्पर्धालुः शतमघः नीजवेषः येत्य अश्वं हृत्वा तव तनयाद् पराजितः अभूत्। अन्ते श्लोकस्य सारांशश्च। पृथोः रूपधारी भवान् तत्काले महायागाः कृत्वा स्वयं पूजितवान् खलु। शततम अश्वमेध आरम्भे असूयालुः इन्द्रः तत्र चण्डालवेषे यागभूमौ आगत्य यागाश्वम् अपहृतवान् अपि भवत्पुत्रेण पराजितः अभूत्। इत्येव श्लोकस्य सारांशः। धन्यवादः।